सत्राचितस्त्वमध लुब्धवदर्कलब्धं दिव्यं स्यमन्तकमणिं भगवन्नयाचीः तत्कारणं बहुविधं मम भाति नूनं तस्यात्मजां त्वयि रतां छलतो विवोढुम् अदत्तं तं तुभ्यं मणिवरमनेनाल्पमनसा प्रसेनस्तद्भ्राता गलभुवि वहन् प्राप मृगयाम् अहन्नेनं सिंहो मणिमहसि मांसभ्रमवशात् कपीन्द्रस्तं हत्वा मणिमपि च बालाय ददिवान् शशंसु सत्राजिद्गिरमनु जनास्त्वं मणिहरं जनानां पीयूषं भवति गुणिनां दोषकणिका ततः सर्वज्ञोऽपि स्वजनसहितो मार्गणपरः प्रसेनं तं दृष्ट्वा हरिमपि गतो भूः कपिगुहाम् भवन्तमवितर्कयन्नतिवयाः स्वयं जाम्बवान् मुकुन्दशरणं हि मां कैः रोद्धुमित्यालपन् विभो रघुपते हरे जय जयेत्यलं मुष्टिभिश्चिरं तव समर्चनं व्यथितभक्तचूडामणिः बुद्ध्वाथ तेन दत्तां नवरमणीं वरमणीं च परिगृह्णन् अनुगृह्णन्नमुमागाः सपदि च सत्राजिते मणिं प्रादाः तदनु स खलु व्रीळालोलो विलोलविलोचनां दुहितरमहो धीमान् भामां गिरैव परार्पिताम् अदितमणिना तुभ्यं लभ्यं समेत्य भवानपि प्रमुदितमनास्तस्यैवादान्मणिं गहनाशयः व्रीलाकुलां रमयति त्वयि सत्यभामां कौन्तेयदाह कथयाथ कुरून् प्रयाते हि गान्धिनेयकृतवर्मगिरा निपात्य सत्राजितं शतधनुर्मणिमाजहार शोकात् कुरुनुपगतामवलोक्य कान्तां हत्वा द्रुतं शतधनुं समहर्षयस्तां रत्ने सशङ्क इव मैथिलगेहमेत्य रामो गदां समशिशिक्षत धार्तराष्ट्रम् अक्रूरयेष भगवन् भवदिच्छयैव सत्राजितः कुचरितस्य युयोजहिंसाम् अक्रूरतो मणिमनाहृतवान् पुनस्त्वं तस्यैव भूतिमुपधातुमिति ब्रुवन्ति भक्तस्त्वयि स्थिरतरः स हि गान्धिनेयस्तस्यैव कापथमतिः कथमीश जाता विज्ञानवान् प्रशमवानहमित्युक्त्वा
मृत्युदीर्णं गर्वं ध्रुवं शमयितुं भवता कृतैव यातं भयेन कृतवर्मयुतं पुनस्तमाहूय तद्विनिहितं च मणिं प्रकाश्य तत्रैव सुव्रतधरे विनिधाय तुष्यन् भामाकुचान्दशयनः पवनेशपायाः